विदिता किल शास्त्रसुधा जलधे महितोपनिषत्कथितार्तनिधे हृदये कलये विमलं चरणं भव शङ्कर देहिकमे शरणम् करुणावरुणालय पालय मा भव सागर चया किल दर्शन तत्त्वमिदम् भव शङ्कर देहि कमे शरणम् भवता जनता सुहिता भविता निज बोध विचारण चारुमते कलयेश्वर जीव विवेकविदम् भव शङ्कर देहि कमे शरणम् भव एव भवानिति मे नितरा जायत चेतसि कौतुकिता मम वारये मोह महाजलादिं भव शङ्कर देहिक मे शरणम् सुकृतिसाधिकृते बहुधा भवतो भविता समदर्शन लालसता अतिदीनमिमं परिपालय माम् भव शङ्कर देहिक मे शरणम् जगतीममितुम् कलिता कृतयो विचरन्ति महामाः सच्चलतः अहि विभासि गुरो भव शङ्कर देहिक शरणम् गुरुपुङ्गव पुङ्गव केतन समतामयता नाहि कोऽसपि सुधी शरणागतवत्सलतत्वनिधे भव शङ्कर देहिक मे शरणम् विदिता न मया विशदैककला न च किञ्चन काञ्चनमस्ति गुरो द्रुतमेव विदेहि कृपां सहजाम् भवशङ्कर देहिक मे शरणम्